ततः प्रजानां पतयः प्राभवन्नेकविंशति पुरुषश्चाप्रमेयात्मा यं सर्वं ऋषयो विदुः विश्वे देवास्तथादित्या वसवोऽथाश्विनावपि यक्षाः साध्याः पश्चाचाश्च गुह्यकाः पितरस्तथा ततः प्रसूता विद्वांसः शिष्टा ब्रह्मर्षयो मलाः राजर्षयश्च बहवः सर्वैः समुदिता गुणैः आपो द्यौः पृथिवी वायुरन्तरिक्षं दिशस्तथा संवत्सरर्तवो मासाः पक्षाहोरात्रयः क्रमात् यत् चान्यत् अपि तत् सर्वं सम्भूतं लोकसाक्षिकम् यदिदं दृश्यते किञ्चित् अद्भुतं स्थावरजङ्घमं पुनः संक्षिप्यते सर्वं जगत्प्राप्ते युगक्षये यथर्तावृतुलिङ्गानि नानारूपाणि पर्यये दृश्यन्ते तानि तान्येव तथा भावायुगादिषु एवमेतदनाद्यन्तं भूतसंहारकारकम् अनादिनिधनं लोके चक्रं सम्परिवर्तते त्रयस्त्रिंशत्सहस्राणि त्रयस्त्रिंशत्शतानि च त्रयस्त्रिंशच्च देवानां सृष्टिः संक्षेपलक्षणा दिवस्पुत्रो बृहद्भानुश् चक्षुरात्मा विभावसुः सविता च रुचिकोऽर्को भानुराशावहो रविः पुत्रा विवस्वतः सर्वे मह्यस्तेषां तथा वरः देवभ्रातनतनयस्तस्य तस्मात् शुभ्राणिति स्मृतः शुभ्राजस्तु त्रयः पुत्रा प्रजावन्तो बहुश्रुताः दशज्योतिश्शतज्योतिस्सहस्रज्योतिरात्मवान् दशपुत्रसहस्राणि दशज्योतेर्महात्मनः ततो दशगुणाश्चान्ये शतज्योतेरिहात्मजाः भूयस्ततो दशगुणाः सहस्रज्योतिषः सुताः तेभ्योऽयं कुरुवंशश्च यदूनां भरतस्य च ययातीक्ष्वाकुवंशश्च राजर्षीणां च सर्वशः सम्भूता बहवो वंशा भूतसर्गाः सविस्तथा भूतस्थानानि सर्वाणि रहस्यं त्रिविधं च यत् वेदयोगं सविज्ञानं धर्मोऽर्थकाम एव च धर्मकामार्थशास्त्राणि शास्त्राणि विविधानि च लोकयात्राविधानञ्च सम्भूतं दृष्टवान् ऋषिः इतिहासाः सवैयाख्या विविधाः श्रुतयोऽपि च इह सर्वमनुक्रान्तम् उक्तं ग्रन्थस्य लक्षणं विस्तीर्यैतन्महत् ज्ञानं ऋषिः संक्षेपमब्रवीत् इष्टं हि विदुषां लोके समासव्यसधारणं मन्वादिभारतं केचित् आस्तिकादि तथा परे तथोपरिचराद्यन्ये विप्राः सम्यक्
अधीयते विविधं संहिताज्ञानं दीपयन्ति मनीषिणः व्याख्यान्तु कुशला केचित् ग्रंथं धारयितुं परे तपसा ब्रह्मचर्येण व्यस्य वेदं सनातनम् इतिहासमिमं चक्रे पुण्यं सत्यवती सुत पराशरात्मजो विद्वान् ब्रह्मर्षिः संशितव्रतः मातुर्नियोगात् धर्मात्मा गांगेयस्य च धीमतः क्षेत्रे विचित्रवीर्यस्य कृष्णद्वैपायनः पुरा त्रीनग्नेनिव कौरव्याञ्जनयामास वीर्यवान् उत्पाद्य धृतराष्ट्रं च पाण्डून् विदुरमेव च जगामतपसे धीमान् पुनरेवाश्रमं प्रति तेषु जातेषु वृद्धेषु गतेषु परमाङ्गतिम् अब्रवीत् भारतं लोके मानुषे अस्मिन् महान् ऋषिः जनमे जयेन पृष्टः सन् ब्राह्मणैश्च सहस्रशः शशास शिष्यमासीनं वैशम्पायनमन्तिके ससदस्यैः सहासीनः श्रावयामास भारतं कर्मान्तरेषु यज्ञस्य चोद्यमानः पुनः पुनः विस्तरं कुर्वंशस्य गांधार्या धर्मशीलतां क्षत्तुः प्राज्ञां धृतिं कुन्त्या सम्यक् द्वैपायनो ब्रवीत् वासुदेवस्य माहात्म्यं पाण्डवानां च सत्यतां दुर्वृत्तं धार्तराष्ट्राणाम् उक्तवान् भगवान् ऋषिः चतुर्विंशतिसहस्रिं चक्रे भारत संहिताम् उपाख्यानैर्विना तावत् भारतं प्रोच्यते बुधै ततो अध्यर्धशतं भूय संक्षेपं कृतवान् ऋषि अनुक्रमणिमत् ध्यायं वृत्तान् तानां समर्वणाम् इदं द्वैपायनः पूर्वं पुत्रमध्यापयस्शुकं ततो अन्येभ्योऽनुरूपेभ्यः शिष्येभ्यः प्रददौ प्रभुः नारदोऽश्रावयद्येवान् असितो देवलपितृन् गन्धर्वयक्षरक्षांसि श्रावयामास वैश्विकः दुर्योधनो मनुयुमयो महाद्रुमः स्कन्दकर्णशकुनिस्तस्य शाखा दुःशासनः पुष्पफले समृद्धे मूलं राजा धृतराष्ट्रो अमनीषी युधिष्ठिरो धर्ममयो महाद्रुमः स्कन्धोऽर्जुनो भीमसेनोऽस्य शाखा माद्रिसुतौ पुष्पफले समृद्धे मूलं कृष्णो ब्रह्म च ब्राह्मणाश्च पाण्डुर्जित्वा बहून् देशान् युधाविक्रमणेन च अरण्ये मृगयाशीलो न्यवसत्यजनस्तथा
मृगव्यवायनिधने कृच्छ्राम प्राप स आपदम जन्म प्रभृति पार्थानां तत्राचार विरुद्धिक्रमः मात्रोरभ्युपपत्तिश्च धर्मोपनिषदं प्रति धर्मस्य वायोः शक्रस्य देवयोश्च तथाश्विनोः तापसैः सह संवृद्धा मातृभ्यां परिरक्षिता मेध्यारण्येषु पुण्येषु महतामाश्रमेषु च ऋषिभिश्च तदा नीता धार्तराष्ट्रान् प्रति स्वयं शिष्यवश्चाभिरूपाश्च जटिला ब्रह्मचारिण पुत्राश्च भ्रातरश्चेमे शिष्याश्च सुहृदश्च वः पाण्डवा एत इत्युक्ता मुनयोऽन्तर्हितास्तदा तांस्ततेर्निवेदितान् दृष्ट्वा पाण्डवान् कौरवास्तदा शिष्टाश्च वर्णः पौरा ये ते हर्षात् चुक्रुशुर्भृशम् आहुः केचिन्न तस्यैते तस्यैत इति चापरे यदा चिरमृतः पाण्डुः कथं तस्येति चापरे स्वागतं सर्वथा दिष्ट्या पाण्डोः पश्याम सन्ततिम् उच्यतां स्वगतमिति वाचो श्रूयन्त सर्वशः तस्मिन्नुपरते शब्दे दिशः सर्वा विनादयन् अन्तर्हितानां भूतानां निःस्वनस्तुमुलोऽभवत् पुष्पवृष्टिशुभा गन्धा शङ्खं दुन्धुभिनिस्वना आसन् प्रवेशे पार्थानान् तद्भुतं मेवाभिभवत् तत्प्रीत्या चैव सर्वेषां पौराणां हर्षसम्भवः शब्द आसीन्महांस्तत्र दिवस्कीर्तिवर्धन तेऽप्यधीत्यखिलान् वेदान् शास्त्राणि विविधानि च न्यवसन् पाण्डवास्तत्र पूजिता अकुतो भयाः युधिष्ठिरस्य शौचेन प्रीतः प्रकृतयोऽभवन् धृत्या च भीमसेनस्य विक्रमेऽर्जुनस्य च गुरुशुश्रूयया कुन्त्या यमयोर्विनयेन च तुतोषलोकः सकलस्तेषां शौर्यागुणेन च समवाये ततो राज्ञां कन्यां भर्तृस्वयंवरां प्राप्तवान् अर्जुनः कृष्णां कृत्वा कर्म सुदुष्करम् ततः प्रभृति लोकेऽस्मिन् पूज्य सर्वधनुष्मताम् आदित्य इव दुष्प्रेक्ष्य समरेष्वपि चाभवत् स सर्वान् पार्थिवान् जित्वा सर्वांश्च महतो गणान् अजहारार्जुनो राज्ञे राजसूयं महाक्रतुम् अन्नवान् दक्षिणावांश्च सर्वैः समुदितो गुणैः
युधिष्ठिरेण संप्राप्तो राजसूयो महाक्रतुः सूनयाद्वासुदेवस्य भीमार्जुनबलेन च घातयित्वा जरासन्धं चैद्यं च बलगर्तितं गर्वितं दुर्योधनमुपागच्छ नर्हणानि ततस्ततः मणिकाञ्चनरत्नानि गोहस्त्यश्वधनानि च समृद्धान् तान् तथा दृष्ट्वा पाण्डवानां तदाश्रियम् ईर्ष्यासमुत्थ्य समहांस्तस्य मन्योरजायत